श्रीमद्देवी भागवतान्तर्गतं मणिद्वीपवर्णना अथ एकादशोऽध्यायी नोटै आरव श्लोकं अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इङ्गितज्ञास्तु पण्डिताः कुशलाः सर्वकार्येषु स्वामिकार्यपरायणाः देव्यभिप्रायबोध्यस्ताश्चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ताः प्रतिब्रह्माण्डवर्तिनां प्राणिनां ताः समाचारं ज्ञानशक्त्या विदन्ति च तासां नामानि वक्ष्यामि मत्तः शृणु नृपोत्तम अनङ्गकुसुमा प्रोक्ताप्यनङ्गकुसुमातुरा अनङ्गमदना तद्वदनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परं शशिरेखा च गगनरेखा चैव ततः पाशाङ्कुशवराभीतिधराः अरुणविग्रहाः विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणम् मुक्तासालादग्रभागे महामारकतोपरः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च षट्कोणमत्र विस्तीर्णं कोणस्तादेवताश्रुणु पूर्वकोणे चतुर्वक्त्रो गायत्रीसहितो विधिः कुण्डिकाक्षगुणाभीति दण्डायुधधरः परः तदा देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तशास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्ति ये सन्ति गायत्री विग्रहाश्च ये व्याहृतीनां विग्रहाश्च ते नित्यं तत्र सन्ति रक्षः कोणे शङ्खचक्रगदाम्बुजकराम्बुजः सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये सन्ति मत्स्यकूर्मादयोऽखिलाः सावित्रिविग्रहाय च ते सर्वे तत्र सन्ति वायुकोणे परस्वक्षमालाभयवरान्वितः महारुद्रो वर्ततेऽत्र सरस्वत्यपि तादृशी ये ये तु रुद्रभेदाः स्युदक्षिणा स्यादयोनृप गौरीभेदाश्च ये सर्वे ते तत्र निवसन्ति चतुष्षष्ट्यागमाये च चा। ये चान्येऽप्यागमा स्मृताः ते सर्वे मूर्तिमन्तश्च तत्र वै निवसन्ति अग्निकोणे रत्नकुम्भम् तथा दधानोनिजहस्ताभ्यां दधानो निजहस्ताभ्यां कुबेरोधनदायकः नानाविधिसमायुक्तो महालक्ष्मीसमन्वितः देव्या निधिपतिस्त्वास्ते स्वगणैः परिवेष्टितः तु महाकोणे मदनो रतिसंयुतः पाशां धरो नित्यं विराजते शृङ्गारामूर्तिमन्तस्तु तत्र सन्निहिताः सदा ईशानकोणे विघ्नेशो नित्यं पुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य या याः सन्ति नृपोत्तम ताः सर्वानि वसन्त्यत्र महेश्वर्यसमन्विताः प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समष्टयः एते ब्रह्मादयः प्रोक्तास्सेवं ते जगदीश्वरीं महामारकतस्याग्रे शतयोजनदैर्घ्यवान् प्रवालसालोऽस्त्यपरः कुङ्कुमारुणविग्रहः